चतुर्थोऽध्यायः हरिः ॐ मा बिभ्राड् बृहत् पिबतु सोम्यं मध्वायुर्दधघ्ना पाता वावृणोतं मा वातजोतोजो अभिरक्षतिकमाना प्रजाः पुकोखपुरुदा विराजते उदूत्यञ्जात वेदसन्देवम् वहन्ति केतवः रशे विश्वाय सूर्यम्बा जेना पावक चक्षसा भूरण्यन्तं जना अनु त्वं वरुण पश्यसि दैव्यावद्वर्जो आगत गौरथेन सूर्य त्वचा मद्वा जगनगौ समञ्जाते तं प्रज्ञतायं वेणस्य तरां देवानां तं प्रज्ञथा पूर्वथा विश्वथे मथा ज्येष्ठता पिम्बरहि खदगुं स्वर्विदं मा प्रतिचेतं व्रजतान् दोहसे दुरिवाशुञ्जयन्तमनुया सुवर्धसे अयं वेनश्चोद्दयप्रश्निगर्भाज्योतिर्जरायूरजत्सो विमाने इममपाग्मसङ्गमे सूर्यस्य शेषोन्न विप्रामतिभिहन्ति चित्रं देवानामुदगादनीकं चक्षुरमित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षको सूर्य आत्मा जगतस्तु कश्च आन इडाभिर्वेदथे सुषष्टि विश्वानरः सविता देव एतो अपि यथा जुवानो मत्सथानो विश्वान् जगदभिवितवे मनीखा यदध्यकच्र वृत्र हन्नुदगा अभिसूर्ज सर्वान्तरेन्द्र देवशे तरणिर्विश्वदर्शतो ज्योतिर्क्रदशि सूर्य भासिलोचनम् तत्सूर्यस्य देवत्वं तन्महित्वं मद्या कर्तो विततग्भुं सञ्झभार जदेतयुक्तहरितः सदस्तादात्रात्रीवासस्तनुते शिवस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यरूपं कृणुते द्यौरूपस्थे अनन्तमन्यदृश्यस्य पाजः कृष्णमन्यदरितः सम्भरन्ति बल्महामसि सूर्यबडादित्यवहाम् असि महस्ते सतो महिमा पालस्य ते धा देव महासि वत्सूर्यस्रवसावहाम् असि सत्रा देव महाम् असि मुना देवानामसुरः पुरोहितो विभुज्योतिरलाभ्यम् श्रायन्त इव सूर्यं विश्वेन्दिन्द्रस्य भक्षत वसूनिजाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरग्गोहसः पिप्रता निर्वद्यात हन्तो मित्रो वरुणो वामहन्तामदितिः सिन्धोः पृथिवी उदद्योः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो जातिभुवनानि पश्यन् ॐ तत्सत्